नमो नमः श्री गुरुपादुकाभ्याम्। कलाभ्यां चूडालंकृतशशिकलाभ्यां निजतपग నాకు సరిగా రా మీరు ముందర అనేస్తే నేను తర్వాత పాడేస్తాను. श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं सदाशिवसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां వందే గురు పరంపరాం. కైలాస శంకర్లకు కాలడి శంకర్లకు నమస్కరిస్తూ శివానందలహరి. ऐंकार ह्रींकार रहस्ययुक्त श्रींकार गूढ़ार्ध महाविभोज ओंकार मर्म प्रतिपादिनीभ्यां नमो नमः श्री गुरुपादुकाभ्याम्. कलाभ्यां चूडालंकृतशशिकलाभ्यां निजतपग फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवन शिवाभ्यां हृदि पून भवाभ्यामानन्दस्फुरदनु भवाभ्यां गतिरियं गळन्ति शम्भो त्वचरितसरित किल्बिषरजो दळन्ति धीकुल्यसरणिषु पतन्ति विजयतां दिशन्ति संसारभ्रमण परितापोपशमनं वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रैवेद्यं हृद्यं त्रिपुरगरमाज्यं त्रिनयनं जटाभारोदारं जलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलद न मन्ये स्वप्नेव तदनुसरणं तत्कृतफलं हरिब्रह्मादीन अपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्भोज भजनं श्रुतौ शास्त्रे वैद्ये शकुनकविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहासे चतुरः कथं ग्राह्यं प्रीति भवमयि कोऽहं पशुपते पशूनां सर्वज्ञ प्रथित कृपया पालय विभो घटो वा मृत्पिण्डो पेणुरपि च धूम्नोऽग्निरचल पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभम् वगसि तरसा तर्कवचसा पदाम्भोज शम्भो परमसौख्यं व्रजसुधी मनस्ते पदाब्जे निवसतु वचस्तोत्रफणितो करश्चाभर्चायां श्रुतिरपि कदा कर्णनविदो तव ध्याने बुद्धि नयनयुगलं मूर्तिविभवे परग्रन्थै किं वा परमशिव जाने परमतः यदा बुद्धिसूक्तौ रजतमिति काचास्मनिमणि जले पैष्ठे क्षीरं
भवति मृगतृष्णा सुसलिलं तदा देवभ्रान्त्या भजति भवदन्यं जडजनो महादेवेशं त्वां मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले भ्रमति कुसुमार्धं जडमति समचैकं चेत सरसिज उमानाथ भवते सुखेनावस्थातुं जनैः न जानाति किम मृगत्वं मशकत पशुत्वं कीटत्वं भवतु विहगत्वादिजननं सदा तत्पादाब्ज स्मरण दलगरि विहारासक्तं चे हृदयमिह किं तेन वपुषा वटुर्वागेहि वा यतिरपि जटी वा तदितरो नरो वाय कश्चित् भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वगसि गुहायां गेहे वा बहिरपि वने वा दृशिखरे जले वा वग्नौ वा वसतु वसते किं वद फलं सदा यश्चैवान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परम कृपया पाहि मुचितं मदन्य कोदीन स्तव कृपण रक्षाति निपुण तदन्य को वा मे त्रिजगति शरण्य पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धु पशुपते प्रमुख्योऽहं तेषा अपि किमुत बन्धुत्वमनयो त्वयैव क्षन्तव्या शिवमदपराधाश्च सकल प्रयत्ना कर्तव्यं मदवनमियं बन्धुसरणि उपेक्षा नो चेत् किं न हरसि भवज्जानविमुखं दुराशा भूयिष्ठा विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैगात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखेनैव लुलितं विरिञ्चि दीर्घायु भवतु भवता वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषं निलिम्पानां श्रेणी निजकनकमाणिक्यमकुटै त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्तन्मूलां पुनरपि भजन्ते हरिमुख कियद्वादाक्षिण्यं तव शिवमदाशा च कियति कदा वा मद्रक्षां वहसि करुणापूरितदृश दुराशा भूयिष्ठे
दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कश्चोपकृतये वदेयं प्रीतिश्चे तव शिवकृतार्धा खलु मोहाटव्यां चरति युवतानाकुचगिरौ नटच्च सशाख स्वटति झटिति स्वैरमभित कपालिं वीक्षो मे हृदय कपिमत्यन्तचपलं दृढं भक्त्या लब्ध शिव भवदधीनं कुरु विभो धृतिस्तम्भधारां दृढगुडनिबद्धां सगमनं विचित्रां पद्माढ्यां प्रतिदिवसं सन्मार्गघटितं स्मरारे मच्चेत स्फुटपटकुटीं प्राप्य विशदं जय स्वामिन् सच्च सह शिवगणैः सेवित विभो प्रलोभाजैरर्ध हरणपरतन्त्रोदनि गृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सगे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णु त्वं दिशसि खलु तस्य फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगत मदृष्ट्वा तत्खेदं कथमिह सगे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सहगणै वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुट विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव निविश्येमि सुखत तवै ब्रह्मादीनां जय जय वचो भिन्नयमिनां गणानां केळिभिः मदकलमहोच्छसककुदि स्थितं नीलग्रीवं त्रिनयन उमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशं कदा वा त्वां दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्य ग्राय स्फुटजलजगन्धान् परिमळ नलभ्यां ब्रह्मजै मुदमनुभविष्यामि हृदये करस्ते हेमाद्रं गिरिशनिकटस्ते धनपतौ गृहस्थे स्वर्भुज मरसुरभिचिन्तामणिगणे शिरस्ते सीतांशौ चरणयुगलस्ते किल शुभे कमर्धं दासेऽहं भवतु भवदर्धं मम नः सारूप्यं तव पूजने शिव महादेवेति संकीर्तने सामीप्यं शिव भक्तिधुर्य जनत साङ्गत्य सम्भाषणे सालोक्यं च चराचरात्मकतनु जाने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थो स्पृहं तत्पादाम्बुजमर्चयामि परमं त्वा चिन्तयाम्यन्वहं
त्वामीशं शरणं व्रजामि वचस त्वामेव याचे विभो दीक्षामे दिश चाक्षुषीस करुण दिव्यैश्चिरं प्रार्थितं शम्भो लोकगुरो मदीय मनस सौख्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस करत पुष्पार्चने विष्णुत गन्धे गन्धवहात्मतान्न पचन् बर्हिर्मुखाजक्षत पात्रे काञ्चन गर्भतास्ति मयि च बालेन्दुचूडामणि शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरु नालं वा परमोपकारकमिदं तेकं पशूनां पते पश्यन् कुक्षिगतान् चराचरगणान् भाग्यस्थितान् रक्षितुं सर्वामर्च पलायनौषध मतिज्वालाकरं भीकरं निक्षितं गरलं गलेन गिलितनोर्गीनमेव त्वया ज्वालोग्रसकलामराति भयदक्षेण कथं वा त्वया दृष्ट किं चकरे धृत करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्ध घटिकवा कण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् कुरु नालं वास कृदेव देव भवत सेवा नतिर्वानुतिः पूजा वा स्मरणं कथा श्रवणमप्यालोकनं मादृशम् स्वामिन्नस्थिरदेवतानुसरणयासेन किं लभ्यते का वा मुक्तिरत कुतो भवति चेत् किं प्रार्थनीयं तद किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनस्थितिरियं चान्यैकथं लभ्यते भ्रशद्देवगणं त्रसं मुनिगणं न सत्प्रपञ्चं लयं पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयप्रदो जोगिनो दृष्टादृष्टमतोपदेश कृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवत किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वगम् भक्तो भक्तिगुणावृते मृदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्ब सदाङ्घ्रि पल्लवयुगं संस्थाप्य संवेत्फलं सत्वं मन्त्रमुदीरयन् निज शरीरागारशुद्धिं वगन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादनम् आम्नायां बुद्धिमादरेण सुमनसङ्गसमुज्जन्मनो मन्थानं दृढभक्तिरज्जु सहितं कृत्वा मथित्वा ततः सोमङ्कल्पतरुं सुपूर्व सुरभिचिन्तामणिं धीमतं निचानन्दसुधां निरन्तर रमा सौभाग्यमातन्वते प्रापुण्याचलमार्गदर्शि स सुधामूर्ति प्रसन्न शिव सोमसद्गणसेवितो मृगधर पूर्णस्तमो मोचक चेतपुष्करलक्षितो भवति चेदानन्दपाधो निधिः प्रागल्भेन विजृम्भते सुमनसा वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिक सुचरित पापं विनाशं गतं कामक्रोधमदादयो विगलिता कालसुखाविष्कृत
ज्ञानानं च महौषधि सुफलिता कैवल्यनाथे सदा माने मानस पुण्डरीक नगरे राजावतंसे स्थिते धियन्त्रेण वचो घटेन कवितकुल्योपकुल्याक्रमे रानीतैश्च सदा शिवस्य चरिताम्भोरासि दिव्यामृते हृत्केदारयुताश्च भक्ति कलमसाफल्यमातन्वते दुर्भिक्षा मम सेवकस्य भगवविश्वेशभीतिसुत पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रजानवती प्रदक्षिण सपर्यालोकनाखण्डने जिह्वाचित्तशिरोङ्घ्रिघस्थ नयनसूत्रैरघं प्रार्थितो माम ज्ञापय तन्निरूपय मुहुर्मामेव मामेव च गाम्भीर्यं परिखापदं घनधृतिप्राकारभुजद्गुण स्तोमश्चाप्तबलं घनेन्द्रियचयोद्वाराणि देहस्थितः विजावस्तु समृद्धिरिच्छखिल सामग्री समेते सदा दुर्गातिप्रिय देव मामक मनो दुर्गे निवासं कुरु मगच्छस्तमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादितिरात मामकमन कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादय स्थानत्वा मृगया विनोद रुचितलाभं च सम्प्राप्स्यसि करलग्नमृगकरीन्द्रभङ्गो घनशार्दूलविखण्डनोस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुगरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दस्साखिशिखान्विते द्विजवरै संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारै फलै दीपिते चेतपक्षिशिखामणे त्यजवृथा सञ्चारमन्यैरल नित्यं शङ्करपादपद्मयुगलिनीडे विहारं कुरु आकीर्णेन कराजिकान्ति विभवैरुज्य सुधा वैभवे राधौ तेऽपि च पद्मराग ललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रगसि स्वेच्छाविहारं कुरु स्थिता मानस राजहंस गिरिजनाधाङ्घ्रिसौधान्तरे शम्भुज्ञान वसन्त संगिनि हृदा रामे गजीर्णच्छद सस्ता भक्तिलता चटा विलसिता पुण्यप्रवाळसिता दीप्यन्ते गुणकोरका जपवच पुष्पा च सद्वासन ज्ञानानन्द सुधामरन्द लहरि संवित्फलाभ्युन्नति नित्यानन्द रसालयं सुरमुनि स्वान्ताभुजाताश्रयं स्वच्छं सद्विदसेवितं कलुषहृत्पासनाभिष्कृतं शम्भुज्ञान सरोवरं व्रजमनोहं सावतं सस्थिरं किं क्षुद्राशय पल्वलभ्रमण सञ्जाताश्रमं प्राप्स्यसि आनन्दामृतपूरित हरपदाम्भोजालवालोद्यत स्थैर्योपघ्नमुपेत्य भक्तिलतिकाकोपशाखान्वित उच्चैर्मानसकायमानसपटलिमाक्रम्य निष्कल्मष निचाभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धित सञ्जारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं
सप्रेम भ्रमराभिराम मसकृत्सनाशोभितं भोगीन्द्राभरणं समस्त सुमनपूजं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवलिङ्गितं सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवलिङ्गितं सेवे श्रीगिरिमल्लिकार्जुन शिवलिङ्गं शिवलिङ्गितं भृङ्गीच्छा नटनोत्कट करिमदग्राही स्फुरन् माधव राधो नादयुतो महासितवपु पञ्चेषु न चादृत सत्वक्षस्सु मनोवनेषु सपुनसाक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतान् श्रीशैलवासी विभु आकाशेन शिखी समस्त फणिननेत्र कलासीनत अनुग्राही प्रणवोपदेश निनदके गीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा वटन्तं मुद वेदान्तोपवने विहाररसिकतं नीलकण्ठं भजे कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदाकर्मठं विजासश्च फलोदयाय सुमनसं सेव्यमीच्छाकृतिं रुचद्भक्तमयूरमद्रीनिलयं चञ्चज्जटामण्डलं शम्भो वाञ्छति नीलकन्धर सदा त्वामे मनश्चातक सन्ध्याघर्मदिनात्ययो हरिकराघात प्रभूतानक ध्यानो वारिदगर्जितं निविशदां दृष्टिच्छटा चञ्चल भक्तानां परितोषबाष्प वितति दृष्टि मयूरी शिव यस्मिन्मुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे अजायामित तेजसे श्रुतिपदे वेजाय साध्यायते विद्यानन्दमयात्मने त्रिजगत संरक्षणो जोगिने जयायाखिल योगिभिः सुरगणैर्गेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने सेयं नतीशं भवे निचाय त्रिगुणात्मने पुरजिते काचायनी श्रेयसे सचायादिकुटुम्बिने मुनिमन प्रत्यक्ष चिन्मूर्तये मायास्पृष्ट जगत्त्रयाय सकलमायान्तसंचारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतीशं भवे निचं सोदरपोषणाय सकलनुद्दिश्य वित्ताशय व्यर्थं पर्यटनं करोमि भवत सेवा न जाने विभो मजन्मान्तर पुण्यपाक बलदस्त्वं सर्वान्तर स्तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्मगम् एको वारिजबान्धव क्षितिनभो व्याप्तं तमो मण्डलं भित्वालोचनगोचरोऽपि भवति तं कोटिसूर्यप्रभ वेज किं न भवस्यवो घनतरङ्गीदृग्भवेन्मत्तम स सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनं समिच्छति यदा नीलाम्बुदं चातकः कोकनदं प्रियं प्रतिदिनं चन्द्रं चकोरस्तदा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदं रोदस्तोयवृतश्रमेण
पदिकश्चायान्तरोर्दृष्टितो भीतस्वस्थगृहं गृहस्थमतिदिदीनं प्रभुं धार्मिकं दीपं सन्तममाकुलश्च शिखिनं सीतावृतस्यं तद चेतः सर्वभयापगं व्रजसुखं शम्भोपदाम्भोरग अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिक स्वाधीनैज विभुं लताक्षितिरुहं सिन्धुसरिद्वल्लभं प्राप्नोति यदा तदा पशुपते पादारविन्दद्वयं चेतो वृत्तिरूपे च तिष्ठति सदा सा भक्तिरेक्षुच्यते आनन्दाश्रुभिरातनोति पुलकनैर्मल्यतश्चादनं वाचा शङ्खमुखस्थितैश्च जठरपूर्तिं चरित्रामृते रुद्राक्षैर्भसितेन देव वपुषुरक्षां भवद्भावन पर्यङ्के विनिवेश भक्ति जननि भक्तार्भकं रक्षति मार्गावर्तितपादुक पशुपतेरङ्गस्य कूचायते गण्डूशाम्बुनिषेचनं पुररिपो दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेष कपलनव्योपगारायते भक्तिं किं न करोच्चवो वनचरो भक्तावतं सायते वक्षस्ताडनमन्तकस्य कठिनपस्मारसम्मर्दनं भ्रुभूत्पर्यटनं समसुरशिरकोटिरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मचेतो मणिद्वादन विहरणं शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वता निर्जर कोटिरोज्ज्वलरत्नदीप कलिकनीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृतश्लेषं भवानीपते ये चेतस्तव पादपद्म भजनं तस्येह किं दुर्लभं क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडा मृगास्ते जन यत्कर्माचरितं मया च भवत प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणमच्चेष्टितं निश्चितं तस्मान्नामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविध परितोष बाष्पपूरस्फुट पुलकाङ्कित चारु भोगभूमिन् चिरपदफलकाञ्चि सेव्यमानां परम सदाशिव भावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकां जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मय देव अस्ति यद् राजमौळे भवदाभरणस्य नास्मि किं पात्रम् अर्हसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभप्रसन्नमूर्तिः अगणितफलदायक प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति आरूढभक्तिगुणकुञ्चितभावचापयुक्तै शिवस्मरणबाणगणैरमोघै निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराज्यलक्ष्मीं जानाजनेन समवेच तमप्रदेशं भित्त्वा महाबलिभिरीश्वरनाममन्त्रै दिव्यासितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिगते शिवते कृतार्था भूदारता मुदवह
सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेशदुर्वासनादि भेदोद्युक्ते दिव्यगन्धैरमन्दे आशाशाटिकस्य पादारविन्दं चेतपेटिं वासितां मे तनोतु कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं जङ्गलक्षण चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतस्तमस्तजगतां वृषभाधिरूढ भक्तिर्महेश पदपुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाक तज्जन्म सस्यमखिलं सफलं च नान्यत् बुद्धिस्थिरा भवितुमीश्वरपादपद्म सक्ता वधूर्विरहणीव सदा स्मरन्ति सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितेव शिवमन्त्रजपेन विन्ते सदुपचारविधिष्वनुबोधितां सवैनया सुहृदं समुपासितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव निजं योगी मनः सरोजदल संचार क्षमस्वक्रमः शम्भो तेन कथं कठोर यमराक्षकवटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं मे मनश्चिन्तय तेतल्लोचनगोचरं कुरु विभो हस्तेन संवाह एष जनिं मनोस कठिनं तस्मिन् नटानीति मद्रच्छायै गिरिसीम्नि कोमलपदं न्यासपुराभ्यासितः नो चेत् दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेजादिषु प्रायसत्सु शिलातलेषु नटन शम्भो किमर्थं तव कञ्चित् काल उमा महेश भवत पादारविन्दाचने कञ्चित् जानसमाधिभिश्च अधिपि कञ्चित् कथा कर्णने कञ्चित् कञ्चिदवेक्षणैश्च